ओम केशवाय नमः, नारायणाय नमः, माधवाय नमः। हाथी लो। हस्तौ प्रक्षाल्य ऋषिकेशाय नमः। ओम गंगाय नमः, यमुनाय नमः, सरस्वती नमः। हस्तौ प्रक्षाल्य श्री नर्मदाय नमः। हाथ धो। ओम हरि ओम। आदित्या वसवो रुद्रा विष्णु देवा मरुतगणाः तिलकन्तो प्रयच्छन्तो धर्मकामार्थसिद्धये। ओम हरि ओम। श्रीकृते लक्ष्मी पदन्यावहो रात्रि पाठे नक्षत्राणि रूपमश्विनौ जातं मयि सन्निखाणा मुम्मयि काणा सर्वलोकं मयि काणा। ओम हरि ओम। मा स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति न तारिक्षो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। प्रखदत्वा मरुतः व्रतमातरः त्वमञ्जावानो विदधि कुजग्मयः अग्निजिह्वा मनवः शूरचक्षसो विद्वेनो देवा अवशाकमन्या। भद्रं कर्णेभिः शृणुयाम देवा, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिर्व्यशेमहि देवहितं यदायुः। शतमिन्नु शरदो हन्ति देवा चित्रा नक्षत्रा तनूनां मा पुत्रासो यस्य पितरो भवन्ति मा नो मध्यारीरिषतायुर्गान्वः। अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वां द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः समीयते ततो नो अभयं कुरु, शं नः कुरु प्रजाभ्यो, भयं नः पशुभ्यः। ॐ शान्तिः सुशान्तिर्भवतु। सीधे हाथ से नमः पे। ओम स्वस्ति श्री महागणाधिपतये नमः। ये उंगली न लगाओ, इसको लगाओ। ओम लक्ष्मी नारायणाभ्यां नमः। ओम उमा महेश्वराभ्यां नमः। ओम वाणी हनुमद्रवाभ्यां नमः। ओम सचिवृंदाभ्यां नमः। ओम श्री मातृचरण कमलेभ्यो नमः। ओम श्री गुरुचरण कमलेभ्यो नमः। ओम इष्ट देवताभ्यो नमः। ओम कुलदेवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम स्थान देवताभ्यो नमः। ओम वास्तु देवताभ्यो नमः। ओम सर्वेभ्यो देवेभ्यो नमः। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत् कर्म प्रदान श्री राधा कृष्ण चरण कमलेभ्यो नमः। श्री सुरभ्यै नमः। हाँ, जो गणेश जी का ध्यान करिए। सीधे हाथ में लीजिए, सीधे हाथ में गणेश जी का ध्यान कर लीजिए। ओम सुमुखश्चैकदन्तश्च कपोलो गजकर्णकः लम्बोदरश्च विकटो विघ्नाशो विनायकः धूमकेतुः गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि। पूजारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्न तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। विनायकं गुरुं भानु ब्रह्मा विष्णु महेश्वरा सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये। संकल्प, संकल्प लीजिए। पहले कुछ पैसा निकाल लो। महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्य श्री ब्राह्मणो द्वितीये परार्धे श्री श्वेतवाराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशति युगे कलियुगे कलिप्रथम चरणे भूर्लोके जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गतः श्री उत्तरगत मथुरा जनपदे कालिंदी तटे श्री वृंदावन धामने श्री राधा मोहन क्रीड़ा स्थली परिक्रमा मार्ग स्थिते मिथिला कुंज राधा मोहन सन्निधाने श्री राधा मोहन गौशाला प्रांगणे यथा नाम संवत्सरे नर नाम संवत्सरे तत्प्रकारांत राक्षस नाम संवत्सरे रवि दक्षिणायने महामंगल पदमासानां मासोत्तमे मासे कार्तिक मासे शुभे शुक्ल पक्षे पूर्णवेलायां। तिथौ भौमवासरान्वितायां भरणी नक्षत्रस्य शुभ नामयो भरणी नक्षत्र शुभ योगे शुभ करणे शुभ राशि चंद्रे शुभ तुला राशि सूर्ये मीन राशि देवराज गुरौ शेषु गृहेषु यथा यथा राशि स्थानेषु शतसु एवं गुणगण विशेषण विशिष्टायाम शुभ पुण्य तिथाओ पूर्णवेलायाम तिथाओ। गोत्र क्या है आपका? सांडिल गोत्रोत्पन्न यजमानस्य सनामने हव नाम राजा राम झा। राजा राम। राजा राम झा। श्री राजा राम शर्मणे हम नामने हम सपत्नी को हम अपना नाम उच्चारण करिए। बोलिए माला देवी नामने हम बोलिए ममात्मनः श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त्यार्थम अप्राप्त प्राप्त लक्ष्मी प्राप्त्यार्थम अहम पूर्वा तीता नेक जन्म संचिता खेल दुष्कृति निर्वृत्ति पौर्य शेरिका आध्यात्मिक त्रिविध पाप स्वकर्माभ्या वशद बाल्य शिशु कुमार पौगंड मतलब बालपन में या युवापन में कोई अपराध हुआ हो तो ये हम यहाँ प्रायश्चित संकल्प है। शिशु कुमार औगंड यवनार्ध वर्ध कास्ति जागृत स्वप्न सुप्तासु देश काल वसेना मनो वाक्यः कर्मिन्द्रियै व्यापारै काम क्रोधादि वशिर भूतः ज्ञानः ज्ञानतः कृतानां करिष्य माणानां शोक लघु वदि संकरणीनां मलिनीकरण जातिभ्रंशकरण पवित्रीकरणानां चासमत कुले दशानां। आप अपने पूर्वजों का ध्यान करिए जिस दशा में हो हैं तो आपके निमित्त यहाँ हम ऐसा ऐसा वृंदावन धाम ने गौदान का कर रहे हैं। ठीक है। चासमत कुले दशानां प्राप्तः प्राप्त शुभ गतीनां वैकुंठ पद प्राप्तये श्री वृंदावन धामने मिथिला कुंज आश्रम राधा मोहन मंदिर प्रांगणे गौशाला स्थिते गो तरणी वैतरणी निवारण कारणार्थे कार्तिक मासे पूर्णवेलायां ग्रहण मध्ये तद ग्रहण मध्ये उपरान्ते श्री सर्वकल्याणार्थ पितृमोक्षकारणार्थ कारणार्थ गौ गौ दान दान महम महम कारिष्ये। छोड़िए। ओम जजागतो जजागतो धैर्यमुदयति दैवन्तसु सुतस्याद दैवैर्गुणकमं ज्योतिरिकन्तन्मे मनः शिवकंकल्पमस्तु। और हजल लीजिए, नाक लगाओ मैया, नाक ले लो हाथ में, अभी लो जल, हाथ लगाओ मैया। तत्रादौ निर्विघ्नता सिद्ध्यार्थे श्री गणेश अंबिका ध्यानम अर्चन पूजनम महम करिष्ये। ओम गणेश जी का ध्यान कर लीजिए, फिर गौ पूजन करके संकल्प। ओम हरि ओम मा गणानां हरि ओम मा गणानां त्वा गणपति गुं हवामहे प्रियाणां त्वा प्रियपति गुं हवामहे निधीनां त्वा निधिपति गुं हवामहे वसोमं आहं जानि गर्भधमा त्वमजाति गर्भधं मा अम्बि अम्बिके अम्बालिके नमानेति कचनः ततसुतः सुभद्रिकां कापीलवासिनं मा। ओम स्वस्ति श्री महागणाधिपतये नमः। थोड़ा ठीक है, एक कम लीजिए, एक गणेश जी पर ये से ना, यहाँ ठीक लगा दो। ओम गन्धद्वारानुराधक्रान्तपुष्टाम्बरीधुणीं ईश्वरीं सर्वभूतानां तामिहो प्रभयश्रियं मा। ओम वस्त्रो वस्त्रं समर्पयामि। ओम हरि ओम वस्त्रो नैवेद्यं निवेदयामि। थोड़ा जल छोड़ दो नीचे। आचमनं जलम समर्पयामि। प्रार्थना कर लीजिए गणेश जी की। ओम विघ्नेश्वराय वरदाय तुरप्रियाय लंबोदराय सकलाय जगद्धिताय नागाननाय तृतीयार्घ्य विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। ओम गणेश अंबिकाभ्यां प्रार्थना पूर्वकं नमस्कारोमि। श्री षोडशमातृकेभ्यो कुलदेवीभ्यो नमः। प्रार्थना पूर्वकं नमस्कारोमि। अब चलिए खड़े हो जाइए। अब कोई बात नहीं, नहीं मारते। चलो थोड़ी ऐसे दूर से छींटे लगा दो, पैर में चल। हाँ कोई बात नहीं, गिरा देंगे, हमने कर दिया ना। लो मैया थोड़ी गौ को पकड़ो, हमें पकड़ो, उड़ा दो आप। सीधी उड़ा दो, याद लगा दी माता जी, देख लेना फोटो दे दूंगा। कोई बात नहीं। अब ऐसा करो, रुको, पूछ पकड़ा दो। थोड़ा पूछ पकड़ लो। लो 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 राम राम पुष्टाम करे गणे वितरम धर्मभूतानां ताम। एक लड्डू लेके तो खिला दो, नैवेद्य दो लड्डू ले आओ। प्राण रोग मज्विनो भ्यासम मातरण्य काणा मम काणा सर्वलोकम मयि काणा। लो कलावा पकड़ो, लो आप भी हाथ लगा लो, उसको दक्षिणा रख लो, दक्षिणा रखो को। बोलो श्री विष्णु, हाथ लगाओ, आप भी लगा लो। दोनों भी आप नहीं, आपको ऊपर हाथ रहना चाहिए, मैया का नीचे रहना चाहिए, ठीक है? सीधा हाथ, हाँ सीधा हाथ, यही सीधा, यही तो है। कलियुगे कलियुगे कल्पसंचरणे भूर्लोके जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गते श्री उत्तरप्रदेशान्तर्गत काजरा श्री वृंदावन धाम है मिथिला कुंज आश्रम है श्री राधा मोहन सन्निधाने श्री गौशाला गौशाला स्थिते यथा नाम संवत्सरे नन्नाम संवत्सरे रवि दक्षायणे महामंगल पदमाशा नाम मासोत्तमे मासे कार्तिक मासे शुभे शुक्लपक्षे पूर्णवेलायां तिथौ भौमवासरान्वितायां भरणी नक्षत्रस्य शुभयोगे शुभकरणे शुभराशिते चन्द्रे शुभराशिते सूर्ये शुभराशिते देवराज गुरौ शेषु गृहेषु यथा राशि स्थानेषु शतसु एवं गुणगण विशेषण विशिष्टायां सुपुण्यतिथौ वेलायां तिथौ श्रीचन्द्रग्रहण उपरान्ते कार्तिक मासे श्री पूर्णवेलायां चन्द्रग्रहण उपरान्ते शाण्डिल गोत्रोत्पन्नस्य श्री यजमानस्य सा नाम्ने हम राम राजा राम राजा राम सर्वणे हम नामने हम श्री श्रीमती माला माला देवी सर्वणे हम नामने हम सपरिवारस्य। बोलिए ममात्मनः श्रुति स्मृति पुराणोक्त पुण्य फल प्राप्त्यार्थम अप्राप्त प्राप्त लक्ष्मी प्राप्त्यार्थम प्राप्त लक्ष्म्यः चिर काल सन रक्षणार्थम सकल मन ईशत कामनः सिद्ध्यार्थम सिद्धार्थम श्री श्री चाश्मत कुलेः पुणे प्राप्तः प्राप्त शुभ गतीनां वैकुंठ पद प्राप्तः पूर्वजेनः तद कार्तिक मासे कार्तिक मास ग्रहण मध्ये पूर्णवेलायां तिथौ सर्व कामनः सिद्ध्यार्थे श्री मिथिलाकुंज आश्रमे राधामोहन सेवार्थ गौ दान महम कारिष्ये। दे दीजिए बस, या खवा दो, गौ खिला दो, हाँ? छोड़ देंगे ना। लो हिमांशु जी, लो राधा मोहन के मंदिर को होगा सुरभ्यै नमः। छोड़ ये लो, अब ये अब जो है जितनी आप जय हो जय हो। बस हाथ जोड़ लीजिए, प्रार्थना कर लीजिए। ओम जजाग्रतो दूरमदैति दैवन्त दोष तस्यादैवैति दूरङ्गमं ज्योतिखं ज्योतिरेकं तन्मे मनः। शिव संकल्पमस्तु। प्राणस्य मुखादग्निरजायतः यदगुंहविः प्रजनं मे असुरीरगुं स्वस्तये आत्मशनि प्रजनं लक्षण अग्नि कृजनां बहुलामे वरोत्पन्नं पयोरितु अस्मासु दत्ता जले शीतलीकरणाय साध्याः सन्ति देवाः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ॐ कामधेन्वै च विद्महे श्रीसुरभ्यै च धीमहि तन्नो गौवौ प्रचोदयात्। नाना सुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाणि मया दत्त ग्रहाण परमेश्वरः।